आता शिर्डी माझे पंढरपूर ही आरती होईल. आरतीनंतर दर्शन रांगा सुरू होतील. अब शिरडी माझे पंढरपुर यह आरती होगी. आरती के बाद दर्शन कतार शुरू होगी. श्री सच्चिदानंद सद्गुरु साईनाथ महाराज के जय. हरिः ओम. इदं विष्णुर्विचक्रमे त्रेधानि दधे पदं समूढमस्य वाग्गुसुरे स्वाहा. उद्बुद्ध स्वाग्ने प्रतिजागृहित्वमिष्टापूर्ते सगुंसृजेथामयञ्च अस्मिन् सदस्थे अद्युत्तरस्मिन् विश्वे देवा जजमानश्च सीदत. वंशी विभूषितकरान्नवनीरदाभात् पीताम्बरादरुणबिम्बफलाधरोष्ठात् पूर्णेन्दुसुन्दरमुखादरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने. गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः. सद्गुरु साईनाथ देवताभ्यो नमः. प्रातः पूजनार्थे गन्धाक्षतपुष्पैः सम्पूज्य अथ धूपः वनस्पतिरसोद्भूतो गन्धाढ्यो गन्ध उत्तमः. आग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम्. धूपमाघ्रापयामि. साज्यञ्जवर्ति संयुक्तं वन्दिना योजितं मया. दीपं गृहाण देवेश त्रैलोक्यतिमिरापः. दीपं दर्शयामि. दीपानान्तरेण नैवेद्यं निवेदयामि. चतुष्कोणमण्डलं कृत्वा तदुपरि नैवेद्यपात्रं निधाय गायत्रीमन्त्रेण पात्रं प्रोक्षयेत्. सत्यं बर्हिञ्जामि धेनुमुद्रयाममृतीकृत्य ग्रासमुद्रया. ॐ प्राणाय स्वाहा. ॐ अपानाय स्वाहा. ॐ व्यानाय स्वाहा. ॐ उदानाय स्वाहा. ॐ समानाय स्वाहा. ॐ ब्रह्मणे नमः. नैवेद्यमध्ये पानीयं समर्पयामि. पुनर्नैवेद्यं निवेदयामि. ॐ प्राणाय स्वाहा. ॐ अपानाय स्वाहा. ॐ व्यानाय स्वाहा. ॐ उदानाय स्वाहा. ॐ समानाय स्वाहा. ॐ ब्रह्मणे नमः. नैवेद्यं समर्पयामि. हस्तप्रक्षालनं समर्पयामि. मुखप्रक्षालनं समर्पयामि. करोद्वर्तनार्थे चन्दनं समर्पयामि. तथा च मङ्गलारार्तिकदीपं दर्शयामि. शिर्डी माझे पंढरपूर साई बाबा रमावर बाबा रमावर साई बाबा रमावर. शुद्ध भक्ती चंद्रभागा भाव पुंडलिक जागा पुंडलिक जागा भाव पुंडलिक जागा. याहो याहो अवघे जन करू बाबांसी वंदन साईंसी वंदन करू बाबांसी वंदन. घडू म्हडे बाबा साई धाव पाव माझे आई पाव माझे आई धाव पाव माझे आई. श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय.